रजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधितविविधभूषं दक्षिणामूर्तिमीडे गणेशपटुकस्तुता रतिसाय कामान्विता स्मरारिवरविष्टरा कुसुमबाणबाणैर्युता अनङ्गकुसुमादिभिः परिवृता च सिद्धैस्त्रिभिः कदम्बवनमध्यगा त्रिपुरसुन्दरि पातु नः। पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गः चिद्व्योमस्फारनादौ रुचिभिसरलसद्बिन्दुवक्त्रोर्विमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डक्रियादृक् दन्त्यास्यूयं हठाद्वः प्रदहतु दुरितं शक्तिजनमा गणेशः दन्त्यास्यूयं हठाद्वः प्रदहतु दुरितं शक्तिजनमा गणेशः। प्रपंच सारे हरिलेखायाः अनुष्ठानादि विधानम् अधीयते अस्मादिभिः। तो गायत्र्यादीनां ब्रह्मा गायत्री ब्रह्मा विष्णु लक्ष्मी शिवः रौद्री शिवः पार्वती इत्येते एतासां देवतानां मूर्धनि वदने हृदये गुह्ये पादयोः अङ्गैश्च न्यासादिकं विधाय तत्र यथोक्तविधानेन गायत्रीं न्यसेत् तु गले स्तने तु सव्ये सावित्रीं पुनरपरे सरस्वतीं च गायत्रीं सावित्रीं सरस्वतीं सव्येन्से सरसिज संभवं ब्रह्माणं मुकुंदम हृद्देशे विष्णु पुनर्परांसके शिवश्च अलिकांस पार्श्वकुक्षशु पार्श्वां सा परगलत्हृत्सुचक्रमेण क्रमशः ब्रह्माण्याद्याः विविध विधिवन्यस्तव्या नारायण विधिवत न्यस्तव्याः मातरोष्टमन्त्रितमयैः। तो आदौ एतेषाम् अंश अलिक मूर्धनस्थाने उत्तमांगे अंशद्वयो पार्श्वयो कुक्षिद्वयो पार्श्वयोः अपरगलेषु हृदये च क्रमशः ब्राह्मी माहेश्वरी ब्राह्मी वैष्णवी ब्रह्मा विष्णुः रुद्र सशक्तिकाः न्यस्तव्या विधिवत् न्यस्तव्याः मातरो अष्टौ अष्टमन्त्रितमयि। तदनन्तरम् अष्टमात्रिकाणाम् अर्थात् ब्राह्म्यादीनां ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही ऐन्द्री चामुण्डा महालक्ष्मी एतासां न्यासः उक्तस्थानेषु विधेयः। सजया विजया तथा जिता ह्वया चापराजिता नित्या तदनुविलासिनी दोग्ध्रौ सा घोरा मंगला नवप्रोक्ताः। अष्टमात्रिकानां न्यासानन्तरं नव देवीनां न्यासः क्रियते। ये आधारशक्तिरूपेण अपि केषाञ्चित् मते एता आधारशक्तयः अपि मन्यन्ते, किन्तु विमला उत्कर्षिणी ज्ञाना इत्यादि नामभेदात् अत्र केवलं विशिष्ट एव नव देव्याः सन्ति, विशिष्टाः देव्याः सन्ति। सजया विजया अर्थात् सा इति पादपूरणार्थं जया विजया पराजिता जिता पराजिता। तत्र जया विजया जिता अपराजिता विलासिनी दोग्ध्री घोरा मंगला एतासां नवदेवीनां तस्य परितः अर्थात् ब्राह्म्यादि अष्टकस्य बहिरात् एतासां न्यासः क्रियते। एवं सम्पूज्य पीठं तदनवघटान् पञ्चवाकर्णिकायां पत्राग्रेषु न्यसेत् काञ्चन रजतताम्रोत्फवान् मार्तिकान् वा। तो एवं पीठं निर्माय तस्य उपरि नवघटान् पंचघटान् वा कर्णिकायां पत्राग्रेषु न्यसेत्। तो नवघटान् एवं अष्टौ परितः मध्ये एकः यद्वा नवघटान् एतान् नव जया विजया जिता अपराजिता इत्यादि स्थानेषु नवघटान् न्यस्तव्या। कीदृशा काञ्चन युक्ता रजत निर्मिताः ताम्र निर्मिता मृत्तिका निर्मिता। तत्र यदि मृत्तिका निर्मिताः तत्र किं वर्तते शारदातिलकादिभिः मृण्मये घटे
बहितः बहिरात् चन्दनादिभ्यः उपलेपः विधीयते। तै अग्रे मायायाढ्यं तैर्हरिहरार्णैः, हरिहरार्णैः स्पष्टं भवति न वा? हर ईं तच्च हरिलेखा एव उदाह्रियते। हरि ईं तत्र इकार दीर्घ इकादेशः गुणवृद्धिः ह्रीं तत्रापि हकारे सति अपि ईं का हृल्लेखः निष्पाद्यते और ह्रीं तत्र हर इत्यनेन अपि हर इत्यस्य अग्रे ईंकारं यथात् कामकला बीजं नियुज्य ततः अपि हृल्लेखः एव निष्पद्य उद्ध्रियते। अतएव हरिहरबीजम् इति लिखितम्। हरिहरार्णैः अग्रे दलाग्रे मायया ईकारेण आढ्यं यथा भवति तथा आवीतम् इति योजना। आवीतं परिवीतं परितः एतत्त्रयं षड्गुणितद्वादशगुणितयोरपि समानं। यदि षड्गुणितम् अर्थात् येषां षड्गुणितं यदि येषां आवीतं षड्गुणितम् आवरणं भवति, यद्वा द्वादशगुणितम् आवरणं भवति, षडावरणेपि द्वादशावरणपक्षेपि एवमेव हृल्लेखया सर्वं वेष्टितं स्यात्। तद्यन्त्रं मण्डलं स्वशरीरे न्यस्ताः देवता बहिरात् मण्डलादौ बहिस्थिताः मण्डलादौ यत्र घटस्थापनं भवति तत्स्थानेपि एवमेव ऊहनीयम्। शक्त्याभिः साध्यम् इति पूर्वश्लोकस्य व्याख्या। शक्ति त्रिकोण मध्यस्था हृल्लेखा त्रिकोणं निर्माय क्व मण्डले तस्य अभ्यन्तरे हृल्लेखां लिखित्वा तस्याम् अग्निविभागे आविर्भूत साध्यम् लिखित साध्यनाम इत्यर्थ। आविर्भूत साध्यं साध्यनामं लिखिते तत्र यदि देवदत्तम् इति लिखित्वा अग्निविभागे हकार रकार और तत्र साध्यनाम तत्र पुनः साध्यनाम साधक कर्म नाम। तो देवदत्तम वश्यं कुरु कुरु इति अग्रे पुनः हरिल्लेखा बीजानि शक्ति बीजानि तत्कोणोल्लासिमायम् इति त्रिकोणकोणेषु ईकारलेखनम् उक्तम्। एभिः समायैः आवेष्टितं मायया आवेष्टितं तत्र समाया किं हरि ईं हर ईं इति शक्तिवेष्टनात् तत्र हकार रकार ईंकार ईकार ईंकार हकार रकार ईंकार इति शक्त्यावेष्टनात् बहिर्वेष्टितं तद्बहिर्वर्णैः मातृकाक्षरैः च आवेष्टितम् इत्यर्थः। आयुष्ये मध्यमबीजं मृत्युञ्जयेन वेष्टयेत्। तो मध्यमबीजं रकारः मृत्युञ्जयेन मृत्युञ्जय भवति जुंसः जुंसः इत्यनेन वेष्टयेत्। वश्ये शक्त्या यदानीम् आयुष्यकामः पुष्टिकामः तदानीं मध्यमबीजं मृत्युञ्जयेन मध्यमबीजस्मिन् पक्षे रकारेव मध्यमबीजं यद्वा हृल्लेखा मध्यमबीजं भवति जों पश्चात् हृल्लेखा तदनन्तरं सः। द्वितीय वश्ये शक्तिबीजेन धनश्रियो श्रीबीजेन शक्तिबीजापि हृल्लेखा एव। धनश्रियः धनकामनया श्रीं बीजेन वेष्टयेत्। कीर्तौ अजपया यदि कीर्तिम् इच्छति हंसः अध्ये साध्यनाम लिखित्वा सोऽहम्। यन्त्रजीवादिलेखनं तु सर्वत्र समानम्। तो एतावता ये ब्रह्माण्याद्या विधिवदिति भैरवयोगः सूचितः मन्त्रितमैः आं क्षाम् अंशम् इत्यादि बीजयोगः सूचितम् इति ब्रह्माण्यादीनां तत्र विमला इत्यादीनां जया विजया इत्यादीनां नवशक्तीनां नवशक्तयः ह्रीं श्रीं विघ्नेश्वर्यासनाय नमः इति पीठमन्त्रः। एकं वा कर्णिकायां सुमितरथविनिक्षिप्य कुम्भं यथावत् अत्र वैकल्पिकम् एकं वा कर्णिकायां सुमतिरथविनिक्षिप्य कुम्भं यथावत् पञ्चकुम्भ विधानम् आसीत् नवकुम्भविधानम् आसीत् अत्र वैकल्पिकेन एककुम्भविधानम्। एकमेव कुम्भं यथावत् कर्णिकायां न्यसेत् तत्र सम्पूर्य जलादिभिः सुरभिगन्धेन यद्वा अक्षरौषधि क्वाथेन
तं सम्पूर्य त्रिषु अपि विधिषु लक्ष्यमाणक्रमेण आवाहनं कुर्यात्। तत्र आवाहनमन्त्रं पूर्वमेव दत्तं, पीठमन्त्रं भुवनेश्वरी आसनाय नमः इति आसनादिमन्त्रम्। आवाहनं मधुना वक्ष्यमाणग्रे वक्ष्यति, मधुना महता रवेण साकं विधिना मध्यगतं प्रपूर्य कुम्भम्। महता रवेण साकं, मधुना महता रवेण साकं विधिना मध्यगतं प्रपूर्य कुंभम अभिवाह्य कलाः प्रवेष्टयीत परवराभ्याम मततम नवांशुकाभ्याम। तो महता अर्थात मधुना, मधुना महता रवेण इति मधुना, मधुना भवति मधुः, मधुमाक्षिकं मधु तेन पूरयेत्। महता रवेण महदारवेण तत्र मन्त्रादि उच्चारपूर्वकं यद्वा पञ्चवाद्य घोषपुरस्सरं महतारवेण मधुना महतारवेण साकं यद्वा रवेण साकं कश्चित् पदार्थविशेषः विधिना मध्यगतं प्रपूर्य कुम्भम् अभिवाह्य कलाः प्रवेष्टयीत। तत्र कलानां कुम्भे कुम्भस्थितानां कलानाम् आवाहनं कृत्वा प्रवेष्टयीत, वेष्टनं कृत्वा प्रवराभ्यां अततं नवांशुकाभ्यां तत्र जल तत्र सूत्रादिभिः और नवांशुका ये वस्त्र शगले कुंभौ विष्टेत्। तो ह्रीं भुवनेश्वरी मूर्तये नमः इति मूर्तिमन्त्रः। सुमति इति एकस्मिन्नेव कुम्भेन एककुम्भशक्त्यापादन समर्थ इत्यर्थः। यथावदिति पूर्वपूर्वोक्त पूर्णक्रमः सूचितः। एक कुंभ शक्त्यापादन समर्थ एकेन भवति। पंचकुंभ विधानेन पंचविधा शक्तयः आवाह्यन्ते। नवकुंभ विधानेन तादृशं नवशक्तीनां नवशक्तीनाम् आवाहनं भवति, उपस्थितिर्भवति। तो इत पूर्वोक्त पूर्णक्रमेण ये सुमति इति लिखितं। नवघटपक्षे पूर्णम् आह, पंचकुंभपक्षे पूर्णक्रमं मूत्रेण गोमूत्रेण। पंचगव्य योजन प्रकारमाह कलशांतरार्थम गोमूत्र इति। सर्वाणि च तत्र पंचगव्येषु एकैकं गव्यम् एकैकस्मिन् कलशे पूर्यते इत्यपि अस्य भङ्ग्या अर्थः सूच्यते। बीजे स्त्रे समभियजेदिति बीजानि त्रिकोण बहिष्ठानि वेष्टन बीजानि तेषु गायत्र्याद्या पूज्याः अस्त्रेषु त्रिकोणेषु ब्रह्मादिकं पूजनीयम् इत्यर्थः। गायत्रीं शतमकजे निशाचरोत्थे सावित्रीं पवनगते सरस्वतीं च ब्रह्माणं हुतभुजि वारुणे च विष्णुं बीजे श्रे समभियजेत तथैषमैषे। शतमखजे इंद्रकोणे गायत्री मिलित, निशाचरित्व नैऋत्य कोणे सावित्री, वायव्य कोणे सरस्वती और मध्य वारुणे पश्चिमे ब्रह्मांडम, वारुणे दिशायां पश्चिमायां विष्णु बीजे श्रे समभ्य यजेत तथा ईशमैषे ईशान कोणे ईश्वरम यजेत। रक्ता रक्ताकल्पा चतुर्मुखी कुंडिकाक्षमालेब्जे दधती प्राग्बीजस्था गायत्री तादृशो अग्निगो ब्रह्मा। आसाम देवतानां ध्यानं कीदृशं रक्ता रक्तकल्पा चतुर्मुखी कुंडिका अक्षमाला और कमल पुष्पं धारयति प्राग्बीजस्था गायत्री वर्तते। तादृशोऽग्निगो ब्रह्म और तस्य गायत्र्याः धवः ब्रह्मा अपि तादृशः एव रक्तवर्णः रक्तकल्पः चतुर्मुखः कुंडिका अक्षमाला और कमलपुष्पं धारयन् ब्रह्मा। हरिहरगदाब्जहस्ता विष्णुः यः वारुणे कोणे पश्चिमायां दिशि विष्णुः कीदृशः स्यात्। हरिः चक्रः दरः शङ्खः गदा अब्जः शङ्खचक्रगदा पद्महस्तः
किरीट केयूरहार संभिन्नः निशाचर बीज समुत्था समुत्था सावित्री वरुणगता विष्णुः निशिचर बीज समुत्थिता। निशिचर बीज बीजम क्यों? चंद्र बीज सौम सहबा सकार निशिचर रात्रिचर। अच्छा, तो एवं निशिचर बीज समुत्था सावित्री वरुणगता विष्णु निशिचर बीज अत्र निशिचरः नैऋत्यकोणे सावित्री भवति। मूर्धनिः बहुधादिभिः स्पष्टतया श्रोतुं शक्यते। एवम् आचार्य श्रूयते सम्यक्। ये त्रिपाठी जी, ये महिला किं नाम धेया, ये डॉक्टर गीतिका खेर अत्र प्रविविक्षति। मणि जी ताम् अपि प्रविश्यतां लिङ्क् इति नामधेया दत्त्वा प्रविश्यताम्। निशिचर बीज समुत्था सावित्री वरुणगता विष्णुः वरुणगः तथा विष्णुः निशिचर बीज समुत्था नैऋत्यकोणे सावित्री और वरुण पश्चिमायां दिशि विष्णुः टङ्काक्षाभयवरदान् ददती च तीक्ष्णेन्दुकलितजटा वाणी वायव्यस्ता। वाणी वाग्देवता वायव्यकोणे भवति। सा टङ्क ये कश्चित् अंकुशप्रदशः अक्ष वर अभय इति मुद्रां धारयति। विशदकल्पा तथैश्वरस्त्वैश्रिये ब्रह्माण्याद्यास्तद्बहिरनन्तरं वासवादिका शिक्य एषा वासवादिका शेषा ईश्वरेण सह वासवादिकाः इंद्रादयः ब्रह्माण्यादि ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही ऐन्द्री चामुंडा महालक्ष्मी इति अष्टदलेषु तस्य वही इंद्राग्नि यम निरति वरुण वायु सोम ईशान ब्रह्म अनंत एते बहिरावरण देवता भवन्ति। पूज्या पूर्वोक्तैरुपचारैः सम्यग् इति निजेष्टा तौ आप्त्यै अभीष्टफलप्राप्त्यर्थम् एतेषामपि देवतानां यजनं विधिपूर्वकं पूर्वोक्त उपचारैः पंचोपचारादिभिः एतासां देवतानां पूजनं कुर्यात्। तो अत्र नवकलश पक्षे अष्टमातरा दिक्क्रमशः और मध्ये भवन्ति हृल्लेखाद्या। यदि नवकलशात् तेष्वत संपूज्य मातरो अष्टदिक्क्रमश नवकल अष्टदिक्षु अर्थात अष्टदल पदमस्य प्रतिदले एकैकं कुंभं निधाय तत्र दिक्क्रमेण अष्टमात्रका ब्राह्मादि अष्टमात्रकाः आराधनीय। मध्ये हृल्लेखा मध्यकलशे नवमे कलशे हृल्लेखा आराध्यते। प्रथमं घृतजं ततः कषायम् अष्टकलशाभिः अष्टकलशपक्षे प्रथमे घृतं द्वितीये कषायं तृतीये दधिः चतुर्थे पयः क्वथितम् उष्णं दारोष्णं नहीं पयः कषायम् अथ तैलकषायकौ मधुत्थम् अत्र मधुत्थम् इति माध्वीकवृक्षोत्थम् महुआ इति देशभाषायां भवति। तस्य वृक्षस्य तैलकषायौ कषायकौ द्विजवृक्षात् क्वथितं ततो अभिषिञ्चेत। द्विजवृक्षात् का द्विजवृक्षः किं भवति? ये अश्वत्थ बट औदुम्बरव तस्मात् क्वथितं ततो अभिषिञ्चेत। एतान् परितः निधाय अष्टदिक्षु एभ्यः तत्र घृतादीनि सम्पूर्य एतान् अभिषिञ्चेत। एभ्यः अभिषिञ्चेत एभ्यः अभिषिञ्चेत। द्वारककुम्भघृते रथसलिले पुनरन्तरान्तरासेकं कुर्यात् मुखकरणचरणक्षालनम् अपि साद्रमादिकौ आचमादिकं मंत्री यः अत्र यस्य अभिषेकः भवति यस्य वा पूजनं भवति भुवनेश्वरी क्रमे एवं विधीयते।
प्रतिदेवता क्रमे भिन्नं भिन्नं अस्य विधानं वर्तते। तो द्वारस्थिते कुम्भादिभिः घृतैरथ घृतादिकुम्भैः अथ सलिलैः जलेन पुनरान्तरासेकम् कुर्यात् आसेकं कुर्यात् मुख कर्ण चरण मुखकरचरण क्षालनमपि मुखं प्रक्षालयेत् करचरणयोः प्रक्षालनं कुर्यात् आचमनं कुर्यात् विधिवद्दिति कृताभिषेको द्वात्रिंशत् लक्षमथ जपेत् मंत्रम्। तो द्वात्रिंशत् लक्षम एनं मंत्रं जपेत्। कं मंत्रं रिल्लेखा तत्र स्मर्यते भवता व्यधिकार संयुक्तं वीतिहोत्र समन्वितम् अर्धेन्दुलसितं दिव्या बीजं सर्वार्थ साधकम् एवमेकाक्षरं ब्रह्म यतया शुद्धचेतसा ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः। रिल्लिगामत्नस्य प्रतिजपि द्वात्रिंशत् लक्षं जपेत्। तो गुरुणा अनुज्ञातः शुद्ध्यादिकं विधाय न्यासादिकं कृत्वा मण्डलं निर्माय तत्र स्थानां देवतानां अर्चनादिकं विधाय मण्डले एक कुम्भविधान नवकुम्भविधान पञ्चकुम्भविधानेन घृतादिभिः तान् कुम्भान् सम्पूर्य तेभ्यः गुरुणा अभिषेक विधिवत् कृताभिषेको स्वयम् अभिषेकः न क्रियते गुरुणा अभिषिच्यते। तो द्वात्रिंशत् लक्ष मंत्रं जपे। निज कर दत्तार्घ्यामृत जल पोषित भानुमत प्रभो ननुदिदम प्रत्यहम निज कर दत्तार्घ्यामृत दोर्भ्याम सूर्याय भगवते अर्घ्यम दत्वा अमृत जल पोषित अमृत जल अर्घ्यम दत्वा पोषित भानुमत प्रभो भानुमान प्रभु भानुवत् भानुमान प्रभो भवति सूर्यः तम अनुदिनम अर्घ्यादिकं दत्वा अनेन अस्य मंत्रस्य द्वात्रिंशत् लक्ष जपः विधेयः। त्वत्र स्वस्य करैरश्मिभिः सर्वनाडी द्वारा निसृताभिः अर्घ्यामृत विभक्ताभिः आदितमण्डल पर्यन्तं व्याप्ताभिः आदित्याय दत्तानि यानि अर्घ्य यानि यानि अर्घ्यजलामृतानि तैरादित्य भाव आपन्नैः आदित्येच्छया पुनर्विप्रत्यामृतैः पोषितः सन् स्वयमपि भानुवत् प्रभ इत्यर्थः। आदित्य भानुः अर्घ्यप्रियः सदा यत् यत्किमपि स्वशरीरे नाडीजालं विचिन्त्य तस्य नाडीजालस्य करेपि हस्तिजिह्वा इति नामधेय नाडी भवति यद्वा अमृतनाडी भवति अनामिका द्वारेण हृदयात् अनामिका पर्यन्तम् अमृतनाडी प्रसरति तस्य अमृतनाड्याः द्वारेण अमृतस्य स्रावः भवति। तो सूर्याय दीयमाने अर्घ्ये तस्य अमृतनाडी संयोगेन अमृतस्य संयोगं विधाय सूर्याय यत् भगवते सूर्याय अर्घ्यं दीयते तेन अर्घ्यदाता अपि सूर्यसमान एव तेजस्वी विराजमानः भवति। स्वयमपि भानुवत्प्रभा अर्घ्यदानप्रकारस्तु सौरपटले दृष्टा अग्रे अर्घ्यं कथं प्रातःकाले मध्याह्नकाले अर्घ्यदानं कथं भवति सायाह्ने कथं भवति और करे मुद्रा कीदृशी स्यात् तो प्रायशः हस्तेनैव प्रशस्यते तथापि अर्घ्ये अर्घ्यपात्रेण दद्यात् चेत् तस्य पृथक् फलं भवति। अग्रे सौरमन्त्राणाम् अनुष्ठानविधाने यतो हि भुवनेश्वरी अपि हृल्लेखा सूर्यमण्डलान्तर्गत गता एव वर्तते। आदित्यमण्डले लीनां ह्रीङ्कारां सुप्रियां सदा ये देवी भागवते कस्मिंश्चित् प्रसङ्गः आगच्छति कि बृहस्पतिः गुरुणा शप्तः कश्चित् शिष्यः ये कस्य स्तुतिः वर्तते केनचित् अधीतं वा सरस्वतीं नमस्यामि चेतनां हृदि संस्थिताम् यस्य कथा वर्तते ये गुरुणा शप्तः सतु सर्वं विस्मारितवान् याज्ञवल्क्यः पश्चात् भगवते सूर्याय अर्घ्यादिकं दत्त्वा अनेन स्तोत्रेण स्तुत्वा सः भगवतः सूर्यनारायणस्य अनुग्रहेण सर्वं यत्किमपि तस्य अधीतं स्यात् तत् यथावत् उपस्थापितवान्। तो तत्र वर्तते आदित्यमण्डले लीनां
ह्रींकारां सुप्रियां सदा। ह्रील्लेखा आदित्यमण्डले लीना वर्तते, तस्याः आदित्यमण्डले अवस्थितिर्वर्तते इति भावयन् एव जपादिकम् अर्घ्यदानादिकं क्रियते। तो 32 परिमितं हरिलेखायाः जपं कुर्यात्। भूत्वा शक्ति स्वयमतदिनेशेन्दुवैश्वानराणाम् ऐक्यं कुर्वन् प्रणवमनुना शक्तिबीजेन भूयः आकृष्यान्तर्बहिरपि च समाधाय बुद्ध्यैव तेजो जप्यन् मन्त्रं ज्वलनहुतशिष्टान्नभुक् प्रोक्तसङ्ख्यम्। तो भूत्वा शक्ति स्वयमत, स्वयं शक्त्याकार, तत्र पुरा आसीत् शक्तिमयं स्वात्मानं भावयन्, शक्तिरूपं भावयन्। तो यथावत् स्वयं स्वशरीरे अपि शक्त्या तो सम्पूर्णं व्याप्तम् एव अधिष्ठितं, स्वशरीरम् अपि शक्त्या व्याप्तम् अधिष्ठितम् इति भावयन् स्वयमत दिनेशेन्दुवैश्वानराणाम् ऐक्यं कुर्वन्, दिनेश इन्दु वैश्वानराणाम् ऐक्यं कुर्वन् प्रणवमनुना, प्रणवे दिनेश तत्र कला भवन्ति, सूर्यस्य 12, इन्दोः 16, वैश्वानरस्य 10, एतेषाम् ऐक्यं कुर्वन् शक्तिबीजेन भूयः हरिल्लेखया, हरिल्लेखाबीजेन आकृष्य अन्तर्बहिरपि समाधाय बुद्ध्या एव तेजः अन्तर्बहिरपि समाधाय मन्त्रं जप्य, जप्यान् मन्त्रं ज्वलनहुतशिष्टान्नभुक् प्रोक्तसङ्ख्याः। उक्तसङ्ख्याः 32 लक्षं जपं कुर्यात् और हुतशिष्टान्नभुक्, हुतशिष्टं यदि 12 लक्षं जपः क्रियते तो शतत्रय आहुतयः दीयन्ते और 300 तस्य किं भवति, 3,000 आहुतिः भवति और 300 तर्पणं मार्जनम् इत्यादि क्रमः वर्तते। ज्वलनहुत शिष्टान्नं भुक्, हुतशिष्टान्नं, तस्य हुतशिष्टस्य नाम भवति विघसः, विघसान्नं। यज्ञशिष्टार्शिनः सन्तो मुच्यन्ते सर्वकिल्बिषै इति गीतावचनात् हरिल्लेखया आहुतिं दत्त्वा अवशिष्टम् अन्नं भुङ्क्ते इति शिष्टान्नभुक् प्रोक्तसङ्ख्यं, तत्र प्रोक्तसङ्ख्यम् इत्यनेन 32 इत्यस्य। यदि यज्ञादिकं यदि होमः न क्रियते तर्हि तस्य ब्राह्मणेन द्विगुणितं करणीयम्, अर्थात् 64 लक्षपरिमितं जपः करणीयः। क्षत्रियेण त्रिगुणितं क्रियते, अर्थात् 1,000,000 कति 1,00,00,000 कतिचित् भवति। 90 अष्टोत्तरशतसङ्ख्या जपः करणीयः और शूद्रेण चतुर्गुणितं क्रियते। तो एवं होमादि अकरणे यदि होमः क्रियेत तर्हि अर्थम् एव भवति। अथ तो हविष्या प्राशी नक्ताशी वा जपेत मनुञ्चैवं। हविष्यप्राशी स्यात्, अग्निहोत्रं विधाय ये अग्निहोत्रिणः भवन्ति अन्यथापि तैः अग्निहोत्रं यावत् अग्निहोत्रं न क्रियते तावत् किमपि न स्वीक्रियते। अन्नपानादि हुत्वा, वह्नौ हुत्वा तदवशिष्टं भुक्त्वा एव तेभ्यः, हेतु तत्र प्रातराशः भवति। और नक्ताशी भवति सूर्यास्तपर्यन्तं केवलं जब प्रतिदिनं नियतसङ्ख्या जपं विधाय तदनन्तरं होमादिकं कृत्वा और तस्य यज्ञशिष्टं वश्नीयते। तो एवं कुर्वाणः एवं मनोः जपं कुर्वन् परिपूर्णायां नियमितजपसङ्ख्यायां समारभेद होमम्। तो प्रतिदिनं यावत् संख्या जपः भवति तावत् संख्या जप्त्वा तदनन्तरं होमः कुर्यात्। तो यदि कदाचित् पूर्वमेव होमः क्रियेत पश्चात् जपः इति न कुर्यात्, जप नियतसंख्या होमं जप्त्वा तदनन्तरम् एव होमादिकं कुर्यात्। तो होमविधि हविष्यं किं स्यात्, जपात् दशांशं जुहुयात्, अधाष्टद्रव्यैर्गुणक्षौद्रघृतावसिक्तैः वर्णौषधिः सिद्धजलाभिषेकं कृत्वा द्विजानाभ्यवहारयेत् च। अष्टद्रव्यैः गुड़ क्षौद्र घृत इत्यादिभिः सिक्तम् अभिषिक्तं वर्णौषधीः अकारादि क्षकारान्त पर्यन्तानां यस्य वर्णस्य औषधिः
तत्तत् औषधिम् आदाय क्वाथं निर्माय तस्य जलेन अभिषेकं कृत्वा, तो अभिषेकं कृत्वा आत्मनः अभिषेकं यङ्मण्डलयन्त्रादौ स्थिताया भगवत्याः अभिषेकं कृत्वा ध्वजान् अभ्यवहारयेत् च। द्विज ब्राह्मणभोजनादिकम् अपि अत्र विधीयते। ततोस्य प्रत्ययास्त्येवं जायन्ते जपतो मनुम् अधिष्ठितं निष्यदीपं निस्तमिस्रं गृहं भवेत्। तो अस्य प्रत्ययाः एवं जायते यत्र भुवनेश्वरी भगवत्याः जपः पुरस्चरणं क्रियते तत्र अधिष्ठितं निशि अदीपं निस्तिमिस्रं गृहं भवेत्। तत्र यद्यपि दीपादीन् निर्वाप्य अपि और यदि अस्य जापकः तद् यत्र भवति तत्र तस्य प्रभया एव सर्वं प्रहजमानं भवति। तमिस्रे अपि अन्धकारे अपि तस्य गृहे प्रकाशः भवति। उदा दीपमालिकादि अवसरे सर्वं दीपादिकं प्रज्वाल्य प्रभा भवति, आभा भवति। तद्वत् दीपादिकं विनापि तस्य गृहं निस्तमिस्रं गृहं भवेत्। ततः कृत्वा जपहरासं समुपासीत शक्तितः युक्तात्मा नित्ययोगेन प्रागुक्तविधिना अर्चयेत्। ततः जपरासम् अर्थात जपरहासं जपं किंचित् ये समुपासीत शक्तितः शक्त्या जपस्य ये ह्रासम् इति अत्र कस्मिंश्चित् विशिष्टे अर्थे प्रोक्तम्। किंचित संख्या विशेषम संपदा पुरस्सरणे तो महा अधिकं क्रियते तदनन्तरम् एकसहस्रं पंचशतं वा वर्णन्ते। जी तदनन्तरं ततः कृत्वा शक्तिह्रासम् अत्र बहिरर्चनस्य पूर्वमेव विहितत्वेन इह अविधेयत्वात् षड्गुणितं सङ्गृह्णाति शक्ति शक्ति प्रशस्त इति। शक्तिर्मध्यस्था हृल्लेखा यया प्रत्यस्तत्साख्यम्। अत्र काम्यकर्म इत्यादिषु किञ्चित् न्यूनं न्यूनं कृत्वा यद्वा यावत् संख्याकं तत्तु कुर्यादेव ततोपि किञ्चित् स्वल्पं किञ्चित् अतिरिक्तं जप्त्वा ततः कृत्वा जपहरासं समुपासीत शक्तितः हृल्लेखा मंत्रेण उपासीत ये बाह्य अर्चनादिकं कुर्यात्। युक्तात्मा नित्ययोगेन प्रागुक्तविधिना अर्चयेत्। प्रागुक्तविधिना युक्तात्मा नित्ययोगेन अवहितकरणेन्द्रिय संचारवान् भूत्वा भगवत्यै तत्तत्उपचाराणि समर्पयेत् इति। अश्वत्थ विप्राङ्घ्रिप बिल्वनाम्नां तरकारिकप्लक्षकसेव्यतानां प्रसारिणी काश्मरी रोहिणीनाम् उडुम्बरी पाटली डुण्डुकानां फलं फलार्धं त्वथकर्षमर्धं तेषां तु भागः कथितक्रमेण एतैः श्रितेनाथ जलेन चासो सम्पूरणीयः कलशो यथावत्। ये अश्वत्थ विप्राङ्घ्रि ब्रह्मवृक्षः वा भविष्यति। विप्राङ्घ्रिप ब्रह्मवृक्षः बिल्ववृक्षस्य ये तर्कारिक इति सम्यक् न जायते। तर्कारिः प्लक्षवृक्षविशेषः पलाश इति नामधेयः। सेव्यकवृक्ष प्रसारिणी काश्मरी रोहिणी औडुम्बर देशभाषायां गुलर इति पदवाच्यं। पाटली डुण्डुक इत्यादि वृक्षाणां फलं फलार्धं येषां भागम् आदाय श्रितेन अथ जलेन एभ्यः यत् विनिश्रितं जलं विनिस्सरति तेषां फलं फलार्धं कर्षमर्धं इत्यादि भागम् आदाय सम्पूर्ण कलशे यथावत् पूरणीयं। सम्पूर्य कलशो यथावत् प्रत्यब्धसेकाद् भविता शतायु। यदि प्रतिवर्षं तनेन यदि अभिषेकः कुर्यात् चेत् तेभ्यः येषां वृक्ष निःसृतेभ्यः जलेभ्यः जलानां फलार्धं कलशार्धम् इत्यादिकम् आदाय कलशं प्रपूर्य तेन यदि प्रत्यब्धम् अभिषेकः प्रतिवर्षम् अभिषेकः क्रियेत् चेत् तो शतायुर्मेधेन्द्रियवान् रहितश्च रोगैः शतायुर्भवति मेधावान् भवति इंदिरावान् तस्य लक्ष्मी अपि तस्य पार्श्वे पुष्कलं भवति रोगैः स न बाध्यते।
मासेषु जन्म स्वभिषेकतः स्यात्। तो एक वर्ष पर्यन्तं कृते सति एवं भवति, प्रतिमासं कृते सति जन्म मासेषु जन्म स्वभिषेकतः, जन्ममासे यथा इदानीं मेषार्कः चलति, यः मेषार्कमासे यस्य मेषार्के यः जातः तस्य जन्म अभिषेकेन तस्मिन् मासार्के तत्सङ्क्रान्तौ ईदृशेन अभिषेकेन उर्वीपतिं मंशुमहापृथिव्याः स चक्रवर्ती सम्राट् भवति। अर्काभस्तेजसासौ भवति नलिनजा सन्ततं किङ्करी स्यात्। रोगा नश्यन्ति दृष्ट्या तमथ च धनधान्याकुलं तत्समीपम्। देवा नित्यं नमोऽस्मै विदधति फणिनो नैव दंशन्ति पुत्राः। सम्पन्ना स्युः सपुत्राः तनुविपदि परं धाव विष्णोः स भूयात्। तो एवं यह प्रतिमासं स्वजन्म मासे स्वजन्म नक्षत्रे स्वजन्म तृतीये अयने इति यथा ललिता सहस्रनामसु प्रोक्तं स्वजन्म तृतीये अयने, तृतीय अयनः स्वजन्म मासः स्वजन्म नक्षत्रं स्वजन्म दिनम् और स्वजन्म किं भवति दिवसतिथिः। जन्ममासः जन्मतिथिः जन्मनक्षत्रम् और जन्म तृतीयेन जन्म तृतीयम् एव। एवं यः प्रतिमासे यद्वा जन्ममासे प्रतिदिनं प्रतिमासम् एवम् अभिषेकादिकं करोति सो अर्काभः स्वयं सूर्यसमान् तेजस्वी जायते, तेजस्वी भवति। नलिनजा सन्ततं किङ्करी स्यात्, नलिनजा लक्ष्मी तस्य पुरतः किङ्करी वत् तस्य अग्रे भवति। रोगा नश्यन्ति निरोगाः भवति। दृष्ट्या तमथ च धनदाने तस्य दृष्ट्या रोगा नश्यन्ति, यः तं पश्यति तस्य रोगाः प्रणश्यन्ति। तमथ च धनधान्याकुलं तत्समीपम्। तो धनधान्याकुलं तत्समीपं सर्वं धनधान्यादीनां उपस्थानं भवति। देवाः तस्मै नमस्कुर्वन्ति, अस्मै विदधति, नित्यं नमस्ते नमः अस्मै विदधति। फणिनो नैव दंशन्ति पुत्राः, फणिनो नैव दंशन्ति, ये सन्निकृष्टा अपि फणिनः विषधरा अपि तं न दशन्ति। पुत्राः सम्पन्नाः स्युः, तत्र पुत्रकलत्रापि बहु धनाढ्याः भवन्ति। पुत्राः सपुत्राः तनुविपदि सपुत्राः, तेषामपि पुत्रपौत्रादि तनुविपदि परं तदनन्तरं परं धाम विष्णोः स भूयात्। यः लोके सुखं भोक्त्वा अन्ते चापि परां गतिम्। यावत् भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रकी अन्ते चापि। ये किं वर्तते दिवाकर जी, अन्ते चापि परं स्थानं शिवेन सह मोदते। जी स्वामी चरण प्रणम्य जी। या तावत् तिष्ठति मेदिन्यं यावत् भूमण्डलं धत्ते सशैलवनकाननं प्रति पुत्र पौत्र की देहांते प्रभु स्थानम यत् सुरैरपि दुर्लभम प्राप्नोति पुरुषं महामाया प्रसादता लव परमं सौख्यं शिवेन स्मरमोदते। शिवेन सह मोदते। तो अत्र तद्वदिह महामाया प्रसादता, महामाया अपि हरिलेखा एव वर्तते। क्वचित् माया बीजं क्वचित् महामाया बीजं। महामाया बीजस्य उपासकः एवं विधा यलोके सुखं भुक्त्वा अन्ते शिवसाज्यं प्राप्नोति। देवा नित्यं नमस्तस्मै यत् प्राप्नोति परमं स्थानं यत् सुरैरपि दुर्लभं, सुरैरपि यत्र न प्राप्यते तत्र यः प्राप्नोति तो देवाः तं सत्कुर्वन्ति। शक्तिप्रग्रस्तधा साध्यं, शक्तिप्रग्रस्तसाध्यं हरशरकलशं हरशरकलमायावृतं वह्निगेहं द्वाश्रीः प्राप्तमायं प्रतिविवर लसत् शक्तिबद्धं बहिश्च। कोणोद्यत दंडी दंडी त्रिलिपि हरिहरा बद्ध गंडम विलोमारणावीतं कोर्युगाष्टोदरग नृहरिः चिंताश्मगं षड्गुणाख्यं षडंगुल प्रमाणेन वर्तुलं कर्तुरालिखित षडंगुलावकाशेन तद्तद् बहिश्च प्रवर्तयेत्।
ये घट अर्गला इत्यादि मन्त्राणाम् अग्रे भविष्यति विवेचनं तत् श्वः ध्येष्यामः। ओम मातरमे मधुकैटभोग्रह महिषप्राणापहारोद्यमे हेला निर्मित धूम्रलोचन वधे चंडमुंडार्दिनी निःशेषीकृतरक्तबीजदलिनी नित्यं निशुम्भावहे शुम्भध्वंसिनी संहराश दुरितं दुर्गे नमस्ते। अच्छा, मृगेंद्र तंत्रे वयम ऊह और किम जपः ऊह इति एतान् द्वयोः समावेशेन अष्टांगयोगः भवति। अस्य इत्थं योगाङ्गानि युक्ता फलम् येषाम् अविधातुम् आह येषु व्यस्तसमस्तेषु कृतयत्नस्य योगिनः। येषु योगांगेषु और येषां तत्र पुरा हेतुः तत्र हेयोपादेय इत्यस्यापि अत्र अनेन श्लोकेन संगतिर्लभते। व्यस्तसमस्तेषु हेयेषु उपादेयेषु पक्षेषु प्रतिपक्षेषु एवं आहत्य यह योगी ऊहाद्वारेण यस्य योगिनः ऊहा अर्थात ये प्रातिभम ज्ञानम अर्थात संप्रज्ञात समाधि सवितर्क समाधि इत्यादि दशासु यह एवं विवेचने एवं अस्य ज्ञाने समर्थः जायते योगी कृतयत्नस्य योगिनः विविधा शक्तयः विभान्ति व्याप्यभानोरिवत्पिषः न तमीष्टे नरः कश्चित् रक्षो दानवमानवाः रोरुचानमतीत्यैतान् दृक्क्रिया प्राणचोदिता प्रोचिता दृक् क्रिया प्राणरोचिषा अर्थात् तस्य आभा प्रभया ईदृशः देदीप्यमानं ज्वाज्वल्यमानः स तु योगी जायते यत् ये रक्ष दानवमानवाः तं दर्शयितुम् असमर्थाः भवन्ति न शक्नुवन्ति। तो अत्र मुनिः प्रश्नयति मुनिनः अत्र जिज्ञासा क्रियते निवृत्तिर्मनसो हेतुः संसर्गात् प्राणखेदनं निवृत्तिर्धारणादीनां मूलं सर्वस्य तत्ततः और न शक्यं विस्तरात् वक्तुं तत् प्रसंग भयाद् विधेः प्रश्नस्य अवश्यवाच्यत्वात् तथा अपि उद्देश्यते। तो ये प्रष्टम श्लोकार्धेन विस्तरेण सुरश्रेष्ठ विप्रकृष्टं च यत्सिकं यद अन्यत् साधनं किंचित् योग सिद्धेश्च तम कथ्यते। योगिनां बहु कष्टं भवति आसन प्राणायामादि यंत्रणासु इत्यादिभिः यंत्रितानां योगिनां सिद्धिर्भवति न वा भविष्यति इत्यपि निश्चितं नास्ति। महता कष्टसाध्यं योग। तो अत्र आगमिकाः तांत्रिकाः तमेव योगफलं भगवत्याः परदेवतायाः प्रसादनेन शक्तिपातेन गुरुणा लब्धशक्तिपातेन छिन्न पाशादिच्छेदनेन अंजसैव प्राप्नोति। गोशब्दो गिरिवर्धते सनियतं योगं विना सिद्धिः। तो गोशब्दः तत्र गौ इति गकार योगं विना गकारं विना सिद्धितः तत्र बीज इत्यादीन् उद्दिश्य अस्य बीज मंत्रस्य सिद्धिर्भवति गकारं विना अर्थात औकारमात्रम् उच्चार्य स तु अस्य अभ्युपासकः अस्य उपासकः सिद्धः भवति। द्वितीयः गौशब्दो गिरिवर्तते गिरिगिरायां यद्वा सहस्रारपदमे सहस्रारपदमस्यपि गिरा इति गिरिवर्तते गिरि इति गिरिशिखरे पर्वतमूर्धनि पर्वतमूर्धा अपि कैलासशिखरे एव भवति। कैलासः यः कैलास स कैलास ईश्वरः तत्र कैलासः पर्वत ईश्वरः तत्र सहस्रार एव कैलास इति मन्यते आगमिकैः। तो तत्र स्थितः ये गौ शब्दः अनुसन्धधातुः योगं विना एव सिद्धिं प्रयच्छति। तो एवं योगशास्त्रोक्ता बह्व्यः सिद्धयः योगसिद्धयः सुखोपायेन अपि प्राप्यन्ते। तो एतद् विषयकं प्रश्नः भरद्वाजः सदाशिवाय परमेश्वरं पृच्छति। तत् सुरश्रेष्ठ संसर्ग निवृत्ति धारणादीनां सर्वस्य यत् मूलं वर्तते तत् अहं विस्तरेण ज्ञातुम् इच्छामि।
इंद्रियार्थ संसर्गान् मनसो या निवृत्तिर्विरतिः तस्या किल प्राणायामाः कारणत्वेन इष्यन्ते। प्राणादि जयाधि मनसो वश्यता भवति। प्राणायामेन प्राणायामेन यतो हि प्राणवायुः दश इंद्रियेषु मनसि च और बुद्धौ प्राणवायुः एतान् व्याप्नोति सूत्रात्मना। तो इंद्रियार्थ संसर्गात् मनसो या निवृत्तिर्विरतिः तस्याः किल प्राणायामः कारणत्वेन इष्यते। स्वने तु वर्तते पराञ्जिखानि व्यतिरिणत स्वयंभू तस्मात् परां पश्यति नान्तरात्मा कश्चित् धीरः प्रत्यगात्मानमैक्षत् आवृत्य चक्षुरमृतत्वमिच्छत्। निसर्गतः अपि स्वरसतोपि इंद्रियाणि स्वविषयान् प्रति धावन्ति, स्वविषयान् प्रति गच्छन्ति। किन्तु प्राणायामेन इंद्रियाणां गतिः व्याहन्यते। एकः ये अस्मिन् श्रीधरी टीकायां वर्तते, ये श्लोकः किं वर्तते, एक श्रीमद्भागवते वन्दे महापुरुषते चरणारविन्दम् हेम सदा परिभवगनमभीष्टदोहम् तीर्थास्पदम शिवव्यंजन तत्पदन्य विद्याधवाभिभूतम वंदे पुरुषे शरणान्। श्रीधर स्वामिना न वंशीधरी टीकायां परिभवगनमभीष्टदोहम् परिभवगनः परिभवः इंद्रियाणि तेषां प्रवृत्तिं हन्ति, प्रवृत्तिं विच्छिनत्ति इति परिभवगन भगवतः चरणारविन्द स्मरणेन इंद्रियाणां बहिर्मुखा प्रवृत्तिः विच्छिद्यते। अतएव परिभवगनमभीष्टदोहम्। तो परिभवगने यदि इंद्रियाणां वृत्तिं अनुसृत्य विषयेन्द्रिय सन्निकर्ष जन्याः प्रतीतिमात्रं यदि उपलभ्यन्ते तो तावदैकफलं भवति। अभीष्टदोहं तत्र कस्यापि प्रेमास्पदत्वं तत्र न भवति विषयेन्द्रिय सन्निकर्षजन्येषु विषयेषु। ततः इंद्रियाणि व्यावृत्य परमात्मस्वरूपे परमप्रेमास्पदे परमात्मनि यदानीं विधीयते तदानीं भवति अभीष्टदोहम्। अभीष्टं नाम यत् सर्वेभ्यः अभीप्स्यते सर्वानर्थनिवृत्तिः परमानन्दप्राप्तिश्च सर्वेषाम् अभीष्टं तस्य दोहनं भवति भगवतः चरणारविन्दयोः ध्यानेन। इहापि तस्या किल प्राणायामः कारणत्वेन इष्यते। इंद्रियाणां प्राणायामः इंद्रियाणाम् अंतर्मुख प्रवृत्ति हेतु प्राणादि जयाधि मनसो वश्यता भवति। प्राण तस्मात् प्राणस्य विषये वर्तते छान्दोग्ये यथा शकुनिः सूत्रेण प्रबद्धः दिशं दिशं पतित्वा अन्यत्रायतनम् लब्ध्वा स्वबन्धनमेवोपाश्रयते एवमेव प्राणबन्धनं सौम्य मनः प्राणरूपसूत्रेण निबद्धः। तो तत् प्राणायामः प्राणादिजयाधि मनसो वश्यता भवति। यथा सूत्रेण निबद्धः प्राणस्थानीयसूत्रेण निबद्धः मनरूप पक्षीरूप मनः यथा इतस्ततः स्वबन्धनम् एव उपाश्रयते एवमेव प्राणेन मनः निबद्धः। मनसः गतिः मनसा एव व्याहन्तुं न शक्यते। अतएव प्राणायामात् प्राणादिजयाधि मनसो वश्यता भवति। सा च मनस इंद्रियेभ्यो निवृत्तिर्धारणादीनां हेतुः। सा नाम निवृत्तिः इंद्रिय निवृत्तिर्विरतिः सा निवृत्तिः धारणादीनां हेतुः। अतश्च हेतोः तत्प्राणखेदनं सर्वस्य धारणादेर्मूलम् इति कृत्वा विस्तरेण उच्यताम् इति मुनिः ईश्वरं पृच्छति। तच्च अन्यद् योगसिद्धिर्विप्रकृष्टमङ्गाङ्गितया साधनं स्थितं हि तम् इत जीर्णाशन निर्बाधस्थानात्
निर्वादन स्थानाध्यास अध्यासनादि शौचादि वा तदपि भगवन् अमरेश्वर अस्मभ्यः अस्मभ्यम् अभिधीयताम् इति मुनेः प्रश्नः। तो अत्र अन्यत् वियोगसिद्धेर्विकृष्टम् अंगांगितया साधनं, तो अंगस्य अंगतया यत् साधनं भवति तच्च अस्माकं कृते बहुधा अविधेयम् इति अत्र उत्तरम्। मुनेः एवं पृच्छते और भगवता प्रत्युत्तरं दीयते न शक्यं विस्तराद् वक्तुं तत्प्रसंगभयात् विधेः। तो प्रसंगभयात् अस्य विधेः अत्यधिकं किं वर्तते, विस्तरः वर्तते, अतएव तत् सम्यक् वक्तुं निरूपयितुं न शक्यते। तो प्रश्नस्य अवच्यवाच्यत्वात् प्रश्नं च अतीव अनिवार्यं वर्तते। अस्य प्रश्नस्य समाधाने अकृते सति योगे प्रवेशः न स्यात्, अत एव उद्देश उच्यते। उद्देशः नाम संक्षेपः। संक्षेपेण अस्य प्रत्युत्तरं वदामि। विधि प्रदर्शकत्वेन उपचारात् शास्त्रेऽपि विधि व्यपदेशः। विधि प्रदर्शकत्वेन उपचारात् शास्त्रेऽपि विधि व्यपदेशः विस्तरेण वक्तव्ये अभिधीयमाने शास्त्रस्य अतिविस्तर प्रसंगः स्यात् इति विस्तरेण तावत् अभिधेयं वक्तुम् अयुक्तम्। तो शास्त्रेऽपि विधि व्यपदेशः वर्तते। शास्त्राध्ययनम् अपि तत्र सूत्राणि सन्ति, भाष्यं वर्तते, वार्तिकं वर्तते, टीका वर्तते। तो एवं तस्य विस्तरः अपि क्रमशः भवति। सहसा सूत्राणामेव तावत् कश्चित् विस्तरः प्रतिपादयितुं न शक्नोति। अत एव तत्र विस्तरेण अविधेयं वक्तुम् अयुक्तम्। यथा यथं विस्तरविहिरवो हि श्रोतारः। तो विस्तरविहिरवो श्रोतारः अपि भवन्ति यथा यथं विस्तरविहिरवः। श्रोतारश्च यावदावश्यकं यावदनिवार्यं तत् सूक्ष्मतया अधिगन्तुम् इच्छन्ति। तस्य महत् विस्तरे न कोऽपि महत् विस्तरं न कोऽपि, सर्वेपि विस्तरविहिरवः। प्रसक्तानुप्रसक्तिभीति वर्तते सर्वेषाम्। अत एव संक्षेपेण अर्थात उद्देशेन यत् अस्माभिः अत्र प्रतिपाद्यते इति ईश्वरवचः। तद् यथा यथं विस्तरविहिरवो श्रोतारः तथापि अवश्यवक्त्यत्वात् वक्तव्यत्वात् प्रश्नस्य उद्देशः संक्षिप्त सकलविधिनिरूपणं क्रियते। तत्र आदितः तदङ्गतया स्थितं शौचं संक्षेपतो वक्तुम् आह। तो एतावता यद् तत्र केवलं प्राणायामम् आरभ्य और प्राणायाम प्रत्याहार धारणा ध्यान समाधि जप और ऊह इतेषां प्रतिपादनं कृतं। तो येषामपि परम्परया येषु समर्पकत्वेन यमनियमानाम् इदानीं प्रसङ्गः आगच्छति। तच्च कथं भवति, इतस्तरङ्ग ये भगवतेऽपि वर्तते यमान् अभीक्ष्णशः सेवेत न तथा नियमान् बुधः। अहिंसा सत्य ब्रह्मचर्य अस्तेय अपरिग्रहान् वस्तुतः सेवेत, तत्र न तथा नियमान् बुधः। शौच संतोष तपस्वाध्याय ईश्वर प्रणिधानादीनां तथा येषु वैकल्ये सति अपि यदि यमेषु सम्यक्तया निष्ठिताः तर्हि अपि बाधा नास्ति। तत्रापि भाष्येषु ब्रह्मचर्यवृत्ति योगी युञ्जीत सततं विगतभिः ब्रह्मचर्यवृत्ति सतत ब्रह्मचर्य इति पदस्य त्रिश्रवण और अग्निहोत्र भिक्षाटनादीनाम् अतीव गौणत्वम्। ब्रह्मचर्यं तत्र ऊर्ध्वरेतस आश्रमे स्थितिः यद्वा तत्र वीर्यनिरोध एव तावत् ब्रह्मचर्यस्य वास्तविक तस्य मुख्य अर्थः। अत्र मूत्रादि उत्सृज्य विधिवत् एकार्धशतसप्तभिः मृद्विलिङ्गगुदासभ्य हस्तयुगमानि शौचविधानं मूत्रोत्सर्ग दीर्घशंका लघुशंकाया अनन्तरं विधिवत् एकार्धशतसप्तभिः। तो एक अर्धदश पंच सप्तभिः मृद
लिंगगुदा सभ्य हस्तयुगमानि शौचैः तत्र एकालिंगे गुदित्यस्य तथा वामकरे दश उभयो द्वादश प्रोक्तं पादयो त्रिमितम् इति तत्र तन्त्रान्तरे अस्मदादीनां स्मार्तानां पक्षे एवमेव भवति शौच द्विर्व्रती त्रिरपः पीत्वा द्विर्विज्ञाननं द्विर्व्रती त्रिरपः पीत्वा द्विर्व्रती अर्थात द्विवारं ये किं कृत्वा प्रोक्षणम् आचमनीयम् और खानी ततो खानी च संस्पृशेत् खवाहु नाविरतकानि द्विस्त्रिवारं शौचिताधरः विण्मूत्रोत्सर्गं विधिवत्तिति सामान्यशास्त्र विधि अनतिक्रमेण कृत्वा सामान्यशास्त्रेषु यत् भवति अतः केचन यत् यदि कश्चित् जनाः प्रौढमनोरमाम् अध्येति तेन लघुसिद्धान्तकौमुदी ज्ञातं स्यात् इत्येव अनुमीयते एवमेव यः अन्तरङ्गयोगेषु साक्षात् प्रविष्टः ईश्वरः अन्तरयोगम् आदौ उपदिशति तेन एवमेव पूर्वमेव ज्ञातं यत् यमनियमादिषु पूर्वमेव निरतः स्यात् तथापि तत्र परम्पराया समर्पकत्वेन येषाम् उपेक्षा न क्रियते इति कृत्वा पुनः एतेषां सर्वान्ते उपदेशः भवति येषां बहिरङ्गानाम् अवगुण्ठितशिराः भूमिः याज्ञिकैतृणैरन्तरितं कृत्वा मूत्रपुरुषे कुर्यात् तो अवगुण्ठितशिरा वस्त्रादीनां शिरोवेष्टनं कुर्यात् भूमियाज्ञिकैः भूमिः तत्र आज्ञा केषाञ्चित् आनेकपद्धत्याम् आग्नेयकोणे वर्तते क्वचित् नैऋत्यकोणे वर्तते तत्र गत्वा भूमिं ये तृणैराच्छाद्य और दत्तत्तालत्रयः योऽस्मिन् निवसति किम् अपक्रामन्तु किं देवागन्धर्व राक्षसा सर्वेषां मलत्यागं करोमि इत्यादिवत् इति मन्त्रं पठित्वा त्रिवारं छोटिकात्रयं दत्वा और उदङ्मुखो अहनिः नक्तं दक्षिणाभिमुखः तस्य नियमः एवं भवति यत् यदानीं ये दीर्घशङ्कायाः समये सूर्यः दक्षिणभागे स्यात् नक्तं दक्षिण यदि नक्तं दक्षिणाभिमुखः आवश्यकोपाधिं निवर्तयेत तो तर्हि सूर्य अस्तं गच्छन् सूर्यः दक्षभागे भविष्यति इति तत् 150 संख्याभिः मृत्तिकाभिर्यथासंख्यं शिष्णं च पायुं च वामहस्तं उभौ च पाणि शौचयेत् 1 5 10 सप्त संख्याभिः एकालिंगे गुदे त्रिस्र अस्माकं पद्धतिषु अत्र 5 तथा वामकरे 10 1 2 3 4 वामकरे 10 सप्त संख्या उभयो सप्त इति प्रोक्तं यथासंख्यं चिष्णं गायुं पायुं वामहस्तं उभौ च पाणि शौचयेत् अत्र व्रती ब्रह्मचारी द्विगुणितं वनस्थः त्रिगुणितं और चतुर्णाम समयी साधकादीनां चतुर्णामपि तो समयी साधकानां यतिवत् सन्यासिभिः यतिभ्यः यथा चतुर्गुणितं शौचमाचर्यते तद्वत् क्रियते अर्थात् ये साधारण गृहस्थानां कृते एकं लिंगं गुदि 5 तथा वामकरे 10 उभयोः 7 इति प्रोक्तम् एवं भवति गुदशौच लिंगशौच करशौच पादशौचम् पटूनां द्विगुणितं द्विवारं लिंगे 10 वारं गुदि और 20 वारं वामहस्ते और 7 इत्यस्य द्विगुणितं किं भवति 14 वारम् उभयोः एवं भवति 3 पादयोः एवं भवति वटूनां कृते गृहस्थानां कृते 1 5 10 7 इत्यादि संख्यापूर्वकं शौचं द्विर्व्रतीति समयी साधकादीनां चतुर्णामपि चर्यापादे व्रतित्वम् अव्रतित्वं च वक्ष्यति तो व्रतीनां यद्वा व्रतीनां द्विगुणितं और अन्येषां व्रतित्वम् अव्रतित्वं च वक्ष्यति तथा च अयम् अव्रति विषयः शौचम् अव्रति 1 2 1 5 10 7 इति अव्रति विषयम् व्रति विषयं द्विगुणितं व्रती तु तदेव द्विगुणम् आचरेत् तत्र व्रती इति पदेन कस्मिंश्चित् यज्ञविशेषे दीक्षितः अपि व्रती मन्यते समयव्रती यः कश्चित्
दीक्षाम् अवाप्य कस्मिंश्चित् मंत्र जपादो निरतः स च प्रति भवति तु तदैव द्विगुणितम् आचरेत् ततः त्रिरपः पीत्वा अपः इत्यस्य विस्तरः स्ववेदशाखानुसारी ऊहनीयम् माश परिमिते जले यस्मिन् यावत् परिमिते जले एक सुवर्ण निर्मितं माशं निमज्जति तावत् मात्रं जलं फेनुबुदुदादिरहितं तत्र संहताङ्गुलिभिः ये पितृतीर्थेन अनेन पितृतीर्थेन त्रिः पिबेत् आसन्न जानु इत्यस्य अभ्यन्तरे ये इदानीं ये केवलं योगा इति कुर्वाणाः शीर्षासनं हलासनं और कुक्कुटासनम् उष्ट्रासनम् इत्यादि परिमिताः तेषां न भवति किमपि फलं तेषां योगः व्यङ्गः भवति प्रथमे व्यङ्गे प्रथमे अङ्गे द्वितीये च अङ्गे अपरिनिष्ठितः यदि उपरितनेषु अन्तरङ्गे बहिरङ्गे वा प्रसज्येत तो तस्य केवलं श्रम एव केवलं द्विगुणितमाचरे ततः त्रिरपः पीत्वा दुश्चास्य परिमृज्य अपः पीत्वा मन्त्रपूर्वकं पीत्वा द्विश्चास्यं परिमृज्य अत्र अंगुष्ठमूलेन औष्ठौ परिमृज्य खानि इन्द्रियछिद्राणि संस्पृशेत् ओं वाक् वाक् ओं प्राणः प्राणः ओं चक्षुश्चक्षुः ओं श्रोत्रं श्रोत्रं ओं नाभिः ओं हृदयं ओं कंठं ओं ललाटं ओं मुखं ओं ललाटं ओं शिरसि ओं शिखाया ओं बाहुभ्यां इडोबलम् एवं बाहुनाभि हृदशिरसि च स्पृशेत द्वौ वारौ तीन वारां व अधरोष्टौ चक्षालयेत् अधरोष्टौ अंगुष्ठमूलेन यदा नामग्रहणपूर्वकं क्रियते ओं विष्णुर्विष्णुर्विष्णुर् हरिर्हरिर्हरिः इति त्रिराजम्य अथवा ओं केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः त्रिवारं आचम्य अपः पीत्वा तदनन्तरम् अंगुष्ठमूलेन गोविन्दाय नमः इत्यनेन ओष्ठौ परिमृजेत् पश्चात् ये कृत्वा ये योगिभिः अपि अवश्यं करणीयम् हितजीर्णाशन स्वस्तिस्त्रिकुड्यावेशिते गृहे बाधा शून्ये वनादौ वा श्वासनस्त उगङ्मुखः तो किं योगिनां भोजनं किं स्यात् हितं स्यात् जीर्ण सुजीर्णं पचेलम भोजनम और जीर्णः सुजीर्णं यत् येन निद्रा समाधि इत्यादि ध्यानादि समाधि इत्यादि कुर्वतां तंद्रा न जायेत ये कफवात पित्तादि वैषम्यम न स्यात् एवं सुजीर्ण हितं मितं पथ्यं तत् ये अस्य महद्विस्तरः वर्तते अस्माभिः अधीतं हठयोगप्रदीपिकायाः टीकायां योगिनां किमश्नीयते किं च हेयं किम् उपादेयं तत् महता विस्तरेण तत्र विवेचितं वर्तते स्वस्थस्त्रिगुड्यावेष्टिते गृहे अतीव स्वस्थः त्रिकुड्यावेष्टिते एका कुड्डी भवति खात् परिखा तो तेन एका परिखा द्वितीया परिखा त्रिभिः कुड्डी भित्ति इत्यादिभिः वेष्टिते गृहे ये मठिकायां यद्वा गुहायां वा बाधा शून्ये यत् बाधा त्रिविधबाधा यत्र जनबाधा ये राजभटादिबाधा न स्यात् यत्र वा ये चौर इत्यादि दस्यु इत्यादि बाधा न स्यात् हिंस्रक पक्षी एतेषां सर्प व्याघ्र इत्यादि बाधा न स्यात् तत्र बाधा शून्ये तत्र यदि गृहे स्वगृहे कस्मिंश्चित् मठिकादौ स्थियते तर्हि एवं विधे यत्र वनादौ वा यदि वने स्थियते तर्हि वनं तु सात्विको वासः ग्रामे राजस उच्यते तामसं द्यूतसदनं मन्निकेतं तु निर्गुणम् त्रिप्रकारः भवति वनम् अतीव सात्विकं वने स्थित्वा सात्विकं वृत्तयः सात्विका जायन्ते तत्र अंजसैव चेतः प्रसीदति और तेन योगे निष्ठा सुगरतया जाय भवति यदि गृहे बाधा स्यात् वने स्थियत् श्वासनस्थ उदङ्मुखः स्वकीये आसने स्व आसने उपविश्य उदङ्मुखः अर्थात् उत्तराभिमुखो भूत्वा नमस्कृत्य महेशानम् उमास्कन्दगणाधिपान् महेश्वरं भगवतीं
पार्वतीं स्कंदः स्वामिनम् और गणेशं नमस्कृत्य ऋजुग्रीवा शिरो वक्षा नासाग्राहितदिग्द्वयः। तो तत्र आसनं स्व आसनम् उपविश्य तत्र किं कुर्यात् परमेश्वरं भगवन्तं भगवतीं गणेशं स्कन्दं नमस्कृत्य त्रिवृन्नतः स्थाप्य समं शरीरं ऋजुग्रीवा शिरो वक्ष और दृग्भ्यां संप्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् नासाग्रहितदृग्द्वन्द्वद्वयः पार्ष्णिभ्यां वृषणौ रक्षन्। पार्ष्णिः ये एढी इति पदवाच्यं तत्र वृषण इत्यस्य अधस्तात् समावेश्य सिद्धासनम् एतत् और द्वितीयं दक्षपार्ष्णि लिंगमूले संस्थाप्य और रक्षन् दन्तैर्दन्तान् सस्पृशन्। तो दन्तान् दन्तैर्विचूर्य च ये लिखितं जयेदाको आदौ स्वयं मनः तत्र दन्तान् दन्तैर्विचूर्य च इति अत्र महता यत्नेन यत्नपूर्वकं महता किं नाम धैर्येण एवं कुर्यात्। तत्र वस्तुतः द्वे दन्तान् विचूर्य चूर्णनं कृत्वा तत्र न तिष्ठेत तेन बाधा भवति। अतः एव किञ्चित् स्फारिता स्यात्। एवं नहीं दन्तैर्दन्तान् असंस्पृशन् स्फारितास्यः मुखं विस्फार्य विष्टब्ध बहुविस्फार्य नहीं किंचित विस्फार्य विष्टब्ध देहो दंताग्रे जिह्वाम आदाय सुस्थितः। तो एवं देहम संस्थभ्य स्थिरकायः सन् दंताग्रे जिह्वाम आदाय तो दंत केशांचिन तालुमूले क्वचित दंतमूले जिह्वाम यस्य सुस्थितः सन् रेचयेत शक्तिपर्यन्तं पुटकेनैव मार्। तो पुटकेन नेत्र नासापुटेन शक्तिपर्यन्तं मारुतं रेचयेत् बहिर्निस्सारयेत्। पुटकेन रेचयेदेव मारुतं सरेचकस्तदभ्यासाद् वेद विक्षिप्तकर्मसु क्रमशः शक्तितामेति विक्षिप्त विकृष्ट विषयेष्वपि। उक्तलक्षणस्य प्राणायामेन किं भवति देवीं गुहं वरेश सुस्पष्ट शिरः कण्ठवक्षाः यत्र सुस्पष्ट इत्यनेन स्थिरताय ऋजुः इत्यर्थः। पार्ष्णिभ्यां मुष्कम् उद्घात वशात् अप्लुतौ वा रक्षन् आकुञ्चित शरीरः सुस्थितो दन्तप्रान्तनिहितजिह्वः। अत्र दन्ते इति अस्य दन्तप्रान्तनिहितजिह्वः सन् यथाशक्ति दक्षिणेन नासापुटेन वायुं शरीरान्तस्थं नाडीशोधनार्थं रेचयेत् बहिः निक्षेपयेत्। सर्वादौ शरीरे यत् अनायत्तप्राणः भवति तं दक्षिणाशापुटेन निस्सारयेत्। तदनन्तरं रेचकादि प्रसङ्गः रेचकं कुम्भकं पूरकम् इत्यादिकं कुर्यात्। ये अस्य अस्मात् अग्रे श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासते। नारायण चरणकमलेभ्यो नमः। जन्म मिलते नारायण नारायण।